नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य दशमकथायाः विषये आलोचनां करिष्यामः। एतस्याः दशमकथायाः शीर्षकस्य नाम भवति कुसङ्गस्य फलम्। तर्हि आगच्छन्तु इदानीं तस्य विषये आलोकपातं कुर्मः। हंसनाम्ना कश्चन पक्षी आसीत्। स द्रष्टुमतीव सुन्दरः व्यवहारी कुशलश्चासीत्। स एकस्मिन् मनोहरस्थाने न्यवसत्। यस्मिन् स्थाने स हंसः निवसति स्म तस्मिन् स्थाने एकः काकोऽपि अतिष्ठत्। काकः सर्वदा हंसं विरोधितवान्। कदाचिदपशब्दमपि अवदत्। सर्वदा हंसं समस्यायाम् अथवा असौविध्ये पातयितुमैच्छत्। यस्मिन् मार्गे हंसकाकौ न्यवसतः एकदा एकः पथिकः तेन मार्गेण अगच्छत्। पथिकः अध्वनि वृक्षस्य छायां दृष्ट्वा तत्र व्यश्राम्यत्। तस्य निकटे धनुर्बाणौ चास्ताम्। अस्मात् स धनुर्बाणौ स्वमस्तकस्य निकटे संस्थाप्य अनिद्रत्। कञ्चित् कालात् परं सूर्यस्य किरणाः पथिकस्योपरि पतिताः। एतत् दृष्ट्वा हंसः वृक्षशाखायामुपविश्य स्वपक्ष्मद्वयं विकीरितवान्। येन सूर्यस्य किरणानाच्छाद्य पथिकस्योपरि छाया पतिता। पथिकोऽपि सुखेन निद्रितवान्। तत्रान्तरे कश्चन दुष्टः काकः समागत्य हंसस्य वैरभावस्य प्रतिशोधं नेतुं पथिकस्य मुखे मलत्यागं कृत्वा दूरमगमत्। यदा पथिकः चक्षुरुन्मीलितवान् तदा वृक्षशाखायामुपविशन्तं हंसम् अपश्यत्। क्रोधाद् हंसं बाणेन मारितवान्। तेन हंसः अधः पतितः व्याकुलितः सन् मृतश्च। एताः सर्वाः घटनाः कश्चिद्यात्री ध्यानेन पश्यन्नासीत्। यात्री पथिकं प्रति आगत्य अकथयत्, भोः पथिक, त्वं कस्मात् कारणात् क्रोधेन हंसं मारितवान्।
वस्तुतः तत्कार्यं हंसेन न कृतम् अपितु काकेन कृतम्। एतच्छ्रुत्वा पथिकस्य मनसि खेदः आगतः। स कमप्यबुद्ध्वा निदुष्टं हंसं दण्डितवान् इति हेतोः आत्मानमपराधी इति मतवान्। सारांशः दुष्टजनस्य संगात् सर्वदा दूरे स्थातव्यम्। दुष्टसंगेन न केवलं कार्यहानिर्जायते अपितु मृत्योः आशंका विद्यते। तस्मादुच्यते अप्सु अप्यसतां संगो सद्गुणं घ्नन्ति विस्तृतं। गुणो रूपान्तरं याति तक्रयोगाद्यथा पयः। यथाल्पं दधि सम्पूर्णमेव क्षीरस्य स्वरूपं परिवर्तयति तथैव दुर्जनेन साकं संगकरणे सति स्वस्य व्यापकः सद्गुणमपि नाशयति इति शिक्षा विचार्य दण्डः देयः। अद्य एतावत् पर्यन्तं दशमकथायाः विषये वयं ज्ञातवन्तः। श्वः एकादशकथायाः विषये वयं ज्ञास्यामः। धन्यवादाः। नमो नमः।